ॐ श्रीगुरुभ्यो नमः श्रीगणेशाय नमः ॐ अश्री महामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्खण्डेयऋषिः अनुष्टुप् चन्दः श्रीमृत्युञ्जयो देवता गौरीशङ्कर मम सर्वरिष्टसमस्त मृत्युःशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसाधेवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालाग्निं कालनाशनम् नमामि शिरसा देवं किं नो मृत्युक्करिष्यति नीलकण्ठं भिरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युक्करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युक्करिष्यति देव देवम जगन्नाथम देवेशमृषभद्वजम् नमामि शिरसा देवं किम् नो मृत्यु करिष्यति त्रक्षं चतुर्भुजं शांतं जटा मकुटधारिणं नमामि शिरसा देवं किम् नो मृत्यु करिष्यति भस्मधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसाधेवं किं नो मृत्युक्करिष्यति अनन्तमव्यायं शान्तमष्टमालाधरम् अरं नमामि शिरसाधेवं किं नो मृत्युक्करिष्यति आनन्दं परमं नित्यम् कैवल्यपदधायिनं नमामि शिरसा देवं किं नो मृत्युरिष्यति अर्धनारीश्वर देवं पार्वतीप्राणनायकम् नमामि देवं किं नो मृत्यु करिष्यति प्रलयस्थितिकर्तारामादिकर्तारीश्वरं नमामि शिरसा देवं किं नो मृत्युक्करिष्यति व्योमकेशं भिरूपाक्षं छन्द्रथकृतशेखरं नमामि देवं किं नो मृत्यूकरिष्यते गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो करिष्यति अनातः परमानन्दं कैवल्यापदधायिनीं नमामि शिरसं देवं किं नो करिष्यति स्वर्गापवर्गधातारम् सृष्टिस्तित्यन्तकारणम् नमामि शिरसा देवं किं नो मृत्युक्करिष्यति कल्पायुर्देहि मे पुण्यं या नमामि शिरसा देवं किं नो मृत्युक्करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्यूकरिष्यति उत्पत्तिस्थितिस्संहारकर्तारमेश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्यूकरिष्यति मार्कण्ठेयकृतं स्तोत्रं ह्यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्नीशोरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनम् शुचिर्भूत्वा स्तोत्रं सर्वसिद्धिप्रदायकम् मृत्युञ्जया महादेव त्रायी मां शरणागतं जन्म मृत्युझरारोघैः पीडितं कर्मबन्धनै तावकस्त्वागतः प्राणस्वच्चित्तोऽहं सधा मृड इति विज्ञाप्य देवेशं त्रम्ब्यकाक्यां मनं जपेत् नमः शिवाय साम्भाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः शतङ्गायुर्मन्त्रः श्रीं ह्रीं रैं रः हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय भैरव रूपेण धूनय धूनयं कम्भय कंपय विघ्नय विघ्नय विश्वेश्वर क्षोभय क्षोभय कटु कटु मोहय मोहय हुं पट् स्वाहा इति मन्त्रमात्रेण सामाविष्टो भवति इति श्रीमार्कण्ढेयपुराणि महामृत्युञ्जयस्तोत्रं सम्पूर्णम् ॐ शान्तः शान्तिः सर्वे सुखिनो भवन्तु शांत शांत शांति